अथ पंचमोऽध्यायः। धुंधुकारी को प्रेत योनि की प्राप्ति और उससे उद्धार। सूत उवाच पितरयो परते तेन जननी ताडिता भृशम् क्व वित्तं तिष्ठति ब्रूहि हनिश्चेल्लत्तया न चेत्। इति तद्वाक्य सन्त्रासात् जनन्या पुत्र दुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरेणापि बान्धवः। धुन्धुकारे गृहे तिष्ठत् पञ्चपल्न्यवधूवृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधेः। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन्। यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च। बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यम् अतो राजा ग्रहीष्यते। वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम्। अतोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते। निहत्यैनं गृहीत्वार्थम् यास्यामो यत्र कुत्रचित्। इति ता निश्चयं कृत्वा सुप्तं सम्बन्ध्य रश्मिभिः पाशमकण्ठे निधायास्य तन्मृत्युमुपचक्रमुः। त्वरितं न ममारासौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षिपुः। अग्निज्वालाति दुःखेन व्याकुलो निधनं गतः तं देहं मुमुचुर्गते प्रायः साहसिकाः स्त्रियः। न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च लोके पृष्टा वदन्ति स्म दूरं यातः प्रियो हिनः। आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव त विश्वासं दुष्टानां कारयित्बुधः। विश्वासे यः स्थितो मूढः स दुःखै परिभूयते। सुधामयं वचो यासां कामिनं रसवर्धनम् हृदयं चुरधाराभं प्रियः को नाम योषिताम्। संहृत्य वित्तं तायाताः कुलटा बहुभर्तृकाः धुन्धकारे बभूवाथ महान् प्रेतः कुकर्मतः। वात्यारोपधरो नित्यं धावन् दश दिशोऽन्तरम् शेतातपपरिक्लिष्टौ निराहारः पिपासितः। न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत। अनाथं तं विदित्वैव गया श्राद्धमचेकरत् यस्मिंस्तीर्थे तु संयाते तत्र श्राद्धमवर्तयत्। एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुम् आगतो लक्षितः परैः। तत्र सुप्तं स विज्ञाय धुन्धुकारे स्वबान्धवम् निशीथे दर्शयामास महारौद्रतरं वपुः। सकृन्मेष सकृद्धस्ते सकृच्च महिषोऽभवत् सकृद्दिन्द्र सकृच्चाग्निः पुनश्च पुरुषोऽभवत्। वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोपे निश्चित्याथ तमब्रवीत्। गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमाम् किं वा प्रेतः पिशाचो वा राक्षसोऽसीति शंसनः। सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चै पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः।
ततोऽञ्जलो जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहत पापोऽसौ प्रवक्तुमुपचक्रमे। प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारेति नामतः। स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया। कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः। लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः। अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहम्। वाताहारेण जीवामि दैवाधीनफलोदयात्। अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय। गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत्। गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः। तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत्। गया श्राद्धान्न मुक्तिश्चेत् उपायो न परस्पृह। किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम्। प्रेत उवाच गया श्राद्धशतेनापि मुक्तिर्मे न भविष्यति। उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम्। इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः। शतश्राद्धिर्न मुक्तिश्चेत् असाध्यं मोचनं तव। इदानीं तु निजं स्थानम् अतिष्ठ प्रेतनिर्भयः। त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च। धुन्धुकारे निजस्थानम् तेनादिष्टस्ततो गतः। गोकर्णा चिन्तयामास तां रात्रिं न तदध्यगात्। प्रातस्तमागतं दृष्ट्वा लोका प्रीत्या समागताः। तत्सर्वं कथितं तेन यज्जातं च यथा निशे। विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः। तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान्। ततः सर्वे सूर्यवाक्यं तन्मुक्तो स्थापितं परम्। गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा। तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम्। तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत। श्रीमद्भागवतान् मुक्तिः सप्ताहं वाचनं कुरु। इति सूर्यवच सर्वै धर्मरूपं तु विश्रुतम्। सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदम्। गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः। तत्र संश्रवणार्थाय देशग्रामाज्जनाययोः पङ्ग्वन्दवृद्धमन्दाश्च तेऽपि पापक्षयाय वै। समाजस्तु महान् जातो देवविस्मयकारकः। यदैवासनमास्थाय गोकर्णो कथयत् कथाम्। सप्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः। सप्तग्रन्थयुतं तत्र पश्यत् कीचकमुच्छ्रितम्। तन्मूलछिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ। वातरोऽपि स्थितिं कर्तुम् अशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः। प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजौ करोत्। दिनान्ते रक्षिता गाथा गदाचित्रं बभूवः। वंशैकग्रन्थभेदोऽभूत् सशब्दं पश्यतां सताम्। द्वितीयेह्ने तथा सायं द्वितीयग्रन्थभेदनम्। तृतीयेह्ने तथा सायं तृतीयग्रन्थभेदनम्। एवं सप्तदिनैश्चैव सप्तग्रन्थविभेदनम् कृत्वा स 12 स्कन्ध श्रवणात् प्रेततां जहो। दिव्यरूपधरो जातः तुलसीदाममण्डितः।